यो नमः हरि ओम। सुमुखौ सुंदरतरौ सुनासौ सुखचित्तनौ सुराराधितपादाब्जौ रमानारायणौ स्तुमः। तसतु श्रीमदानन्दतीर्थेन्दुर्नो हृदं वरे यद्वचश्चन्द्रिका स्वान्तसन्तापं विनिकृन्तति। तपस्वाध्याय शुश्रूषा कृष्णपूजा रतं मुनिं विश्वेशमिष्टदं वन्दे परिव्राट् चक्रवर्तिनम्। आपादमौलिपर्यन्तं गुरूणामाकृतिं स्मरेत् तेन विघ्नाः प्रणश्यन्ति सिद्ध्यन्ति च मनोरथाः। श्रीगुरुभ्यो नमः हरि ओम। प्रतिमासं पूर्णप्रज्ञ संशोधन मंदिर द्वारा भारतीय दार्शनिक अनुसंधान परिषत् सहयोगेन तर्कताण्डवगोष्ठी समायोजयिष्यते। तत्र प्रकृते अद्य निर्विकल्पकवादः इति विषयमधिकृत्य गोष्ठी प्रचलति। तत्र महामहोपाध्यायः हरिदासभट्टाचार्यः अध्यक्षपदवीम् अलङ्कुर्वन्ति। तथैव पूर्णप्रज्ञविद्यापीठस्य अध्यापकः तथा सौदे गुरुकुल भाविसमीरगुरुकुलविद्यापीठस्य अध्यापकः वेंकटेश कुलकर्णी आचार्यः तथा पूर्णप्रज्ञविद्यापीठस्य अध्यापकः संजीव देशपांडे आचार्यः एतौ उभौ विद्वांसौ विषय उपस्थापनं कुरुतः। तत्र समारम्भस्यास्य आदौ प्रार्थनां कृत्वा अध्यक्षाणाम् अनुमतिं प्राप्य कार्यक्रमस्य अस्य प्रारम्भं कुर्मः। आदौ आगतानां सर्वेषां मनः स्वीयस्वागतवचनैः तोषयन्ति पूर्णप्रज्ञसंशोधनमन्दिरस्य निदेशकाः आनन्दतीर्थनागसंपिगे आचार्याः। कृष्णाय वासुदेवाय श्रूयते किल? श्रूयते। कृष्णाय वासुदेवाय हरये नतक्लेशनाशाय गोविन्दाय नमो नमः। तपस्वाध्याय शुश्रूषा कृष्णपूजारतं मुनिं विश्वेशमिष्टदं वन्दे परिव्राट् चक्रवर्तिनम्। निर्विकल्पक गोष्ठ्याम् अध्यक्षपदं स्वीकृत्य अस्मान् अनुगृहीतुं समुपस्थिताः विद्वद्भौरेयाः श्रीमन्तः हरिदासभट्टमहाभागाः सर्वे इति वचनानुरोधेन पूर्णप्रज्ञविद्यापीठे अधीयानां छात्राणां सर्वेषां गुरवः अमी हरिदासभट्टाचार्याः अस्मद्गुरुचरणानाम् अत्यन्तं प्रियतमाः, चतुर्ष्वपि शास्त्रेषु कृतभूरिपरिश्रमाः, राष्ट्रपतिपुरस्कारभाजः, कर्नाटकसर्वकारीयपुरस्कारभाजः, अतीव प्रतिभासम्पन्नाः, पाठ प्रवचन अनुवाद वाक्यार्थगोष्ठीषु सर्वदैव स्वप्रतिभां सम्यक् विदुषां समेषां यथा स्फुटं भवति तथा सूचयन्ति प्रदर्शयन्ति अमी गुरुचरणाः। एतेषाम् असाधारणं वैशिष्ट्यमिदमस्ति, यः कोऽपि छात्रः स्वीयसविधे आगच्छतु तस्मै विद्यां प्रदाय प्रतिभाशया अभिवृद्धिम् अमी कुर्वन्ति। सर्वेषामपि विद्यार्थिनां हरिदासभट्टाः अत्यन्तं प्रियतमाः गुरवः। एतेषां श्रद्धया स्वागतं व्याहरामि। स्वागतं। विषयोपस्थापनार्थम् उभौ विद्युत् पल्लवौ अत्र उपस्थितौ डॉक्टर महोदयः, व्याप्या तार्किकः वेदान्ती च मीमांसाशास्त्रे कृतभूरिपरिश्रमः, न्यायशास्त्रपाण्डित्यं कवितापाण्डित्यम् उभयपि एकस्मिन्नेव अधिकरणे अस्मिन् विद्यते इति महतः प्रमोदस्य विषयः। अस्मद्गुरुचरणानां जीवनचरितं विश्वेश विजय जम्पूरिति
अयं विलिखितवान् अस्ति महाभागः प्रतिभानवान् अत्यन्तं सरलः इदानीं स्वेदे गुरुकुले पाठप्रवचनकर्मणि बद्धातरः विद्यते अन्यः विषयोपस्थापना पटुः विद्यते डॉक्टर संजीवाचार्य देशपांडे महाभागः सोपि अस्मदीय पूर्णप्रज्ञविद्यापीठे अध्यापनकर्मणि बद्धातरः न्याये वेदान्ते च रधिष्णः द्वैतवेदान्तकोश निर्माणेऽपि स्वीयं योगदानं प्रदत्तवान् अयं जनः गुरुचरणानां हरिदासभट्टाचार्याणां तथा विद्वत्तल्लजयोः उभयोरपि स्वागतम्। अस्यां गोष्ठ्यां भागग्रहणार्थं समग्रादपि भारतदेशात् भारतकोणात् नैके विद्वत्तल्लजाः उपस्थिताः सन्ति। अस्माकं गुरुकल्पाः पूर्णप्रज्ञशोधसंस्थानस्य अध्यक्षाः श्रीमन्तः रामकृष्णमठमहाभागाः अधुना उपस्थिताः सन्ति। तेपि राष्ट्रपतिप्रशस्तिविभूषिताः विद्वद्धौरेयः अनेकेषां विदुषां विद्योपदेशेन विशिष्टां भगवत्सेवां कृतवन्तः तेभ्यः स्वागतं। तथैव अत्र उपस्थितानां समेषां विदुषां विद्यार्थिनां च स्वागतम् इति शम्। आदौ विषयोपस्थापनं कुर्मः वेंकटेशाचार्य कुलकर्णी एवं संजीवाचार्य देशपांडे। आचार्येभ्यः नमस्कारान् समर्पयामि। इदानीं सञ्जीवाचार्यं प्रार्थये स्वविषय उपस्थापनेन अस्मान् तोषयन्तु। अनन्तकल्याणगुणैकराशिम् अशेषदोषोज्झितमप्रमेयं मुमुक्षुभिः सेव्यमनन्तसौख्यप्रदं रमेशं प्रणमामि नित्यम्। तपस्वाध्याय शुश्रूषा कृष्णपूजारतं मुनिं विश्वेशमिष्टदं वन्दे परिव्राट् चक्रवर्तिनं। श्रीगुरुभ्यो नमः। हरिः ओम्। अस्मद्गुरुचरणान् श्री पेजावर मठाधीशान् सादरं प्रणिपत्य अध्यक्षान् गुरुंश्च सादरं सश्रद्धं प्रणिपत्य निर्विकल्पक वादे निर्विकल्पके प्रमाणभङ्गः इति इमं विषयमधिकृत्य यथा कालम् अनुद्यते। समयः निर्दिष्टः 15 निमिषाः। 15 वा 20 वा कति? 20 निमेषपर्यन्तं। 15 निमेषपर्यन्तम् अवकाशः, तदनन्तरं 5 निमेषं प्रश्नोत्तरं यदि भवति चेत् तस्य अवकाशः। तत्र निर्विकल्पक प्रत्यक्षम् इति नैयायिकैः किञ्चित् प्रत्यक्षम् अभ्युपगतं वर्तते। तच्च अतीन्द्रियं भवति, अतः अनुमानेन तस्य साधनं क्रियते। एतज्जन्मनि प्राथमिकं गौः इति प्रत्यक्षं जन्यविशेषणज्ञानजन्यम् जन्यविशिष्टज्ञानत्वात् अनुमितिवत् इति अनुमानम्। अनुमितौ तावत् जन्यविशिष्टज्ञानत्वम् अस्ति, तथा जन्यविशेषणज्ञानरूप साध्यप्रसिद्धि जन्यत्वम् अनुमितौ अस्ति। तथैव एतज्जन्मनि प्राथमिकं यत् गौः इति प्रत्यक्षमस्ति, तस्यापि विशिष्टज्ञानत्वात् विशेषणज्ञानजन्यत्वम् अस्ति। तच्च विशेषणज्ञानं निर्विकल्पकप्रत्यक्षमेव भवेत् इति कृत्वा निर्विकल्पकप्रत्यक्षसिद्धिः भवति इति अभिप्रायः। अस्य अनुमानस्य अप्रयोजकता शंका परिहाराय
नाम जन्यविशिष्टज्ञानत्वम् अस्तु, जन्यविशेषणज्ञानजन्यत्वं मास्तु इति अप्रयोजकताशङ्कापरिहाराय विशिष्टज्ञानविशेषणज्ञानयोः कार्यकारणभावः अवश्यम् अभ्युपेयः। तादृश कार्यकारणभावश्च कथं सिद्ध्यति इति चेत् यद्विशेषयोः कार्यकारणभावः असति बाधके तत्सामान्ययोः अपि इति नियमेन विशिष्टज्ञानं प्रति विशेषणज्ञानं कारणम् इति कार्यकारणभावः सिद्ध्यति। कथमिति चेत् यद्विशेषयोः कार्यकारणभावः नाम अनुमितिरूप विशिष्टज्ञान विशेषस्य तथा साध्यप्रसिद्धिरूप विशेषणज्ञान विशेषस्य कार्यकारणभावः अस्ति। अतः असति बाधके तत्सामान्ययोः नाम विशिष्टज्ञान विशेषणज्ञानयोः कार्यकारणभावः सिद्ध्यति इति भावः। इति मडौ प्रतिपादितम् अस्ति। तत्र एतन्न्यायविषयत्वं विशिष्टज्ञान विशेषणज्ञान कार्यकारणभावस्य अस्ति वा इति चिन्तनीयं भवति। एतन्न्यायविषयत्वमेव नास्ति। विशिष्टज्ञान विशेषणज्ञान कार्यकारणभावस्य एतन्न्यायविषयत्वं नास्ति। कुतः इति चेत् यद्विशेषयोः कार्यकारणभावः इत्यनेन किं स्वीकृतं? साध्यप्रसिद्धेः अनुमितिं प्रति कारणत्वम् अस्ति इति स्वीकृतं। परन्तु साध्यप्रसिद्धेः अनुमितिं प्रति कारणत्वं नास्ति। यतोहि साध्यप्रसिद्धिः व्याप्तिज्ञानं प्रति कारणं, व्याप्तिज्ञानम् अनुमितिं प्रति कारणं भवति। अतः साध्यप्रसिद्धेः हेतुहेतुत्वम् अस्ति इति कृत्वा अन्यथा सिद्धत्वम् अस्ति। अतः साध्यप्रसिद्धेः अनुमितिं प्रति कारणत्व अभावात् यद्विशेषयोः कार्यकारणभावः इत्यनेन साध्यप्रसिद्धि अनुमित्योः कार्यकारणभावः स्वीकर्तुं न शक्यते। अतः एतन्न्यायविषयत्वं नास्ति। विशिष्टज्ञानं प्रति विशेषणज्ञानं कारणम् इत्यस्य एतन्न्यायविषयत्वं नास्ति। अपि च यदि साध्यप्रसिद्धेः अनुमितिं प्रति कारणत्वम् अङ्गीक्रियते तदापि निर्विकल्पकस्य सिद्धिः न भवति। कुतः इति चेत् साध्यप्रसिद्धिः नाम वह्नित्वेन वह्निप्रसिद्धिः। तादृशप्रसिद्धिरेव वह्नित्वेन वह्निज्ञानमेव पर्वतः वह्निमान् इत्याकारक ज्ञानं प्रति कारणं भवति, न तु द्रव्यत्वेन वह्निज्ञानम्। अतः कीदृश विशेषणज्ञानं कारणम् इति चेत् विशेषणतावच्छेदक प्रकारक
ज्ञानत्वेन विशेषणज्ञानं कारणम् इति वक्तव्यम्। वह्नित्वप्रकारक वह्निज्ञानत्वेन वह्निज्ञानं कारणम् इति वक्तव्यं भवति। तथा च विशेषणज्ञानं कारणीभूतं विशेषणज्ञानं नाम कीदृशं भवति? किञ्चित् प्रकारकमेव भवति। विशेषणतावच्छेदक प्रकारक ज्ञानमेव भवति, न तु निष्प्रकारकं निर्विकल्पकं ज्ञानं भवति। अतः साध्यप्रसिद्धि अनुमित्योः कार्यकारणभाव अङ्गीकारेऽपि न निर्विकल्पकसिद्धिः। अपि च यदि विशिष्टज्ञानं प्रति विशेषणज्ञानं कारणम् इति अङ्गीक्रियते यद्विशेषयोः इति न्यायबलात्, तर्हि यद्विशेषयोः इति न्यायबलादेव विशेष्यज्ञानमपि विशिष्टज्ञानं प्रति कारणम् इति भवतु इत्यापत्तिः भवति। यतो हि यद्विशेषयोः कार्यकारणभावः नाम विशिष्टज्ञानविशेषस्य संशयस्य तथा विशेष्यज्ञानविशेषस्य धर्मिज्ञानस्य च कार्यकारणभावः अस्ति। अतः तत्सामान्ययोः अपि कार्यकारणभावः नाम विशिष्टज्ञानस्य विशेष्यज्ञानस्य च कार्यकारणभावः सिद्ध्यति अनेनैव नियमेन इत्यपि वक्तुं शक्यते। अतः एतन्न्यायबलात् विशिष्टज्ञान विशेषणज्ञानयोः कार्यकारणभावः न संभावितः। अपि च अत्र नियमे तावत् असति बाधके तत्सामान्ययोः अपि इत्यस्ति। यद्विशेषयोः कार्यकारणभावः असति बाधके तत्सामान्ययोः अपि कार्यकारणभावः इत्यस्ति। तथा च बाधक अभावे एव तत्सामान्ययोः कार्यकारणभावः सिद्ध्यति इति भावः। परन्तु अत्र बाधकमस्ति। सामान्ययोः कार्यकारणभावः नाम विशिष्टज्ञानस्य विशेषणज्ञानस्य च कार्यकारणभावः अंगीकर्तुं न शक्यते। यतो हि अत्र व्यभिचाररूप बाधकमस्ति, व्यतिरेक व्यभिचाररूप बाधकमस्ति। विशेषणज्ञानं कारणमित्युक्तं, तादृश कारण अभावेपि विशिष्टज्ञानं जायते इति दृष्टं। कुत्र इति चेत् तद् भवद्भिः एव अभ्युपगतम् इति व्यासतीर्थानाम् अभिप्रायः। नैयायिकाः तावत् पञ्चस्थलेषु एवं वदन्ति। घटाभाववत् भूतलम् इति विशिष्टज्ञानं भवति। अत्र विशेषणं तावत् अभावः। तादृश अभावज्ञान अभावेपि घटाभाववत् भूतलम् इति ज्ञानं जायते। अतः कारणाभावेपि कार्यं दृष्टं, विशेषणज्ञान अभावेपि विशिष्टज्ञानं दृष्टम् इति एकः।
अपि च संयुक्तौ इमौ इत्यत्र संयोगरूप विशेषणज्ञान अभावेपि विशिष्टज्ञानं दृष्टम्। समवेतौ इमौ इत्यत्रापि विशेषणज्ञान नाम समवायज्ञान अभावेपि समवायज्ञानस्य अभावेपि समवेतौ इमौ इति विशिष्टज्ञानं दृष्टम्। अपि च अनुव्यवसायः ज्ञानं गृह्णाति। तत्र व्यवसाये ज्ञाने रजतत्वप्रकारकत्वम् अस्ति। रजतत्वप्रकारकत्वं विशेषणं। तादृश रजतत्वप्रकारकत्वरूप विशेषणस्य ज्ञानं नास्ति चेदपि रजतत्वेन इदं जानामि इति अनुव्यवसायः भवति। अतः विशेषणज्ञानाभावेपि रजतत्वप्रकारकत्वरूप विशेषणज्ञानाभावेपि अनुव्यवसायः भवति। एवम् अभावत्वरूप विशेषणज्ञानाभावेपि अभावज्ञानं भवति। इत्येवं पञ्चस्थलेषु विशेषणज्ञान अभावेपि विशिष्टज्ञानं भवति इति मया स्वीकृतम्। नैयायिकैः एतं स्वीकृतं वर्तते। अतः व्यतिरेकव्यभिचारः अस्ति, अतः बाधकमस्ति इति कृत्वा विशिष्टज्ञान विशेषणज्ञानयोः कार्यकारणभावः न सिद्ध्यति। अपि च एवमेव अंगीक्रियते चेत् निर्विकल्पकज्ञानम् अंगीक्रियते चेत् तर्हि विशिष्ट इच्छां प्रति विशेषण इच्छा कारणम् इत्यंगीकृत्य निर्विकल्पक इच्छा अपि अभ्युपगम्यताम्। कुतः तत्र पक्षपातः इत्यपि आपत्तिः भवति। तदा एवं प्रश्नः भवति, ननु यदि निर्विकल्पकज्ञानं नाम विशेषणज्ञानं हेतुः इति नाङ्गीक्रियते चेत् तर्हि प्रकारत्वनियामकं किम्? गौः इति ज्ञानं भवति। गौः इति ज्ञाने तावत् गोत्वं प्रकारः, गौः विशेष्यभूतः इति नियमः अस्ति। परन्तु तन्नियामकं किम्? सन्निकर्षः नियामकः इति वक्तुं न शक्यते। यतो हि सन्निकर्षः उभयत्रापि अस्ति। गवि गोत्वे उभयत्रापि सन्निकर्षः अस्ति। अतः सन्निकर्षः नियामकः प्रकारत्वनियामकः इति वक्तुं न शक्यते। तर्हि किं नियामकम् इति प्रश्ने संजाते इदमेव वक्तव्यम्। किमिति चेत् विशिष्टधी हेतु विषयत्वं यत्र अस्ति तत्र प्रकारत्वम्। विशिष्टधी हेतु विषयत्वस्यैव प्रकारत्वात् इति वक्तव्यम्। विशिष्टधी हेतुः नाम विशिष्टज्ञानस्य कारणं निर्विकल्पक प्रत्यक्षम्। तादृश निर्विकल्पक प्रत्यक्षस्य विषयः भवति गोत्वम् इति कृत्वा निर्विकल्पक ज्ञान विषयत्वस्य तत्र सत्वात् गोत्वं प्रकारः इति वक्तव्यम्। अतः निर्विकल्पक प्रत्यक्षम् अंगीकर्तव्यम्। विशिष्टधी हेतुत्वेन तस्य अंगीकारः अपेक्षितः
इति वदामः इति चेत् अत्रापि व्यासतीर्थश्रीमत्चरणाः आक्षिपन्ति कथं भवति विशिष्टधीहेतुविषयत्वं प्रकारत्वम् इति चेत् यथा विशिष्टधीहेतुविषयत्वं गोत्वे वर्तते तथैव गवि अपि विशिष्टधीहेतुविषयत्वम् अस्ति। यतोहि निर्विकल्पक ज्ञानम् उभयविषयकं भवति, विशिष्टविषयकमपि विशेषणविषयकं तथा विशेष्यविषयकमपि। अतः विशिष्टधीहेतुविषयत्वस्य उभयत्रापि सत्त्वात् एतादृश निर्विकल्पक अङ्गीकारेऽपि न प्रकारत्वनियमः उपपद्यते। अतः अदृष्टमेव प्रकारत्व नियामकम् इति वक्तव्यं भवति इति कृत्वा निर्विकल्पक प्रत्यक्षस्य अङ्गीकारः न प्रमाणसिद्धः। अनुमानेन वा अथवा अर्थापत्यादिना वा अस्य सिद्धिः न भवति। अतः युगपत् इन्द्रियसन्निकर्षे युगपत् ज्ञानं भवति इत्येव अङ्गीकर्तव्यम् इति निर्विकल्पक विषयक प्रमाण निराकरणं व्यासतीर्थश्रीमत्चरणाः कुर्वन्ति इत्युक्त्वा मम वाग्व्यापारात् विरमामि। नमस्काराः। इदानीं वेङ्कटेशकुलकर्णी आचार्यः विषयोपस्थापनं करोति। अत्र प्रश्नः प्रष्टुं शक्यते वा? आम् आम्। तत्र पूर्वपक्षानुमाने विशिष्टज्ञानस्य विशेषज्ञानपूर्वकत्वं वर्तते इति कृत्वा निर्विकल्पकसाधक अनुमाने नैयायिकैः तत्र यः दृष्टान्तीक्रियते तत्रापि कारणीभूतविशेषणज्ञानस्य सप्रकारकत्वमेव दृष्टं खलु। कुतः अर्थान्तरता यदि चोद्यते कुतः तैः विशिष्टज्ञानं विशेषणज्ञानं विशिष्टज्ञानकारणीभूतं निर्विकल्पकं स्यात् इति उच्यते? कस्तेषां सिद्धान्त इति? विशिष्टज्ञानं प्रति विशेषणज्ञानस्य कारणत्वं स्यात्, निर्विकल्पकेन कुतः भाव्यं? तत्र विशेषणज्ञानस्य निर्विकल्पकत्वं केन सिद्ध्यति इति? भवद्भिः विशिष्टज्ञानस्य विशेषणज्ञानस्य विशिष्टज्ञानं प्रति कारणत्वमेव नास्ति इत्यस्मिन् विषये बहवः विषयाः उक्ताः, किन्तु भवेदपि विशेषणज्ञानस्य विशिष्टज्ञानं प्रति कारणत्वं, तथापि विशेषणज्ञानेन निर्विकल्पकेन किमर्थं भाव्यमिति? नैयायिकानां सिद्धान्तः कः अस्मिन् विषये इति जिज्ञासा। विशेषणज्ञानमपि सविकल्पकं भवति चेत् तत्र दृष्टान्ते अनुमितावपि विशेषणज्ञानस्य भवदुक्तरीत्या सप्रकारकत्वमेव दृष्टं सर्वत्र। आचार्यः, तत्र एतज्जन्मनि प्राथमिकं सविकल्पकं ज्ञानम् इति पक्षः क्रियते। तत्र दृष्टान्ते समन्वयः यदा भवति तदा सविकल्पकमादाय समन्वयः। एवं वा? पक्षे समन्वयः यदा क्रियते निर्विकल्पकम् अनादाय समन्वयः न भवितुमर्हति। सत्यं, समीचीनम्। अतः एतज्जन्मनि प्राथमिकं सविकल्पकं ज्ञानं पक्षः इति कृत्वा तत्र निर्विकल्पकमादाय समन्वयः कर्तुं शक्यः, अन्यथा गतिः नास्ति। गौः इति विशिष्टज्ञानं प्रति विशेषणज्ञानं कारणं नाम गोत्वज्ञानं कारणम्। यदि गोत्वज्ञानमपि कारणीभूतं सविकल्पकं स्यात् तर्हि ज्ञानपरम्परया अनवस्था स्यात्। अतः तत् निर्विकल्पकम् इति तेषां वादः। तत्र दृष्टान्ते सविकल्पकमादाय एव। सत्यं तदेव आक्षिप्तं व्यासतीर्थैः। तत् तेन निर्विकल्पकं न सिद्ध्यति, सविकल्पकमेव वह्नित्वेन वह्निज्ञानमस्ति।
तत्तु ज्ञातं, किन्तु नैयायिकैरपि किमपि वक्तव्यं खलु। एवम् एवं तत्तु गोज्ञानं पक्षीक्रियते तैः। तथा तदपि गोज्ञानम् अस्मिन् जन्मनि प्रथमोत्पन्नमेव। सत्यं सत्यं समीचीनम्। अन्यः प्रश्नः वर्तते, तत्र निर्विकल्पकम् अतीन्द्रियम् इत्यपि उच्यते खलु तैः। एवम् एवं ज्ञानसामान्यम् अनुव्यवसायेन ज्ञायते इति नोच्यते वा तैः? तेषाम् अयं नियमः ज्ञातैकसत्त्वं नास्ति वा? नास्ति, तत्र प्रमेयत्वमेव नास्ति। पश्यतु, तेषां नैयायिकानाम् अयं नियमः वैशिष्ट्य अनवगाहि ज्ञानस्य प्रत्यक्षं न भवति इति। अस्माकम् अनुभवः घटमहं जानामि इति, घटविषयकत्वविशिष्टत्वेनैव ज्ञानं जायते। निर्विकल्पकं घटत्वविशिष्टघटविषयकं न भवति। तस्मात् तद्विशिष्टत्वेन तज्ज्ञानं नैव अधिगन्तुं शक्यते। तथापि ज्ञानस्य ज्ञायमानत्वे विकल्पकत्वं वा निर्विकल्पकत्वं वा कुतः तत्र कारणं भवेत्? अतएव अनुमीयते तत् विशेषणज्ञान कारणम् इति कार्यकारणभावेन तद् अनुमीयते। अनुभवसिद्धश्चेत् अनुभवे कलह योगात् साधनप्रयासः अनावश्यकः। तर्हि ज्ञातैकसत्त्वं नास्ति इत्येव वदन्ति। सत्यं विशिष्य अनवगाहि ज्ञानस्य ज्ञातैकसत्त्वं नास्ति। नास्ति नास्ति नास्ति। पश्यन्तु, नैयायिकाः प्रमेयत्वं केवलान्वयी इति वदन्ति। तत्र ईश्वर प्रमाविषयत्वम् अस्ति, अस्मदीय प्रमाविषयत्वं नास्ति। तदादाय प्रमेयत्वस्य केवलान्वयित्वमपि भवति इति। अन्तिमः प्रश्नः, तत्र विशिष्टधिहेतुत्वेन तत्र निर्विकल्पज्ञानस्य हेतुत्वं विशिष्टज्ञानं प्रति इति यदुक्तं, तत्र सन्निकर्षः नियामकः इति यः विषयः उक्तः सः न ज्ञातः। पुनः शक्यते वा? कः प्रश्नः, किम् उत्तरम्? घटघटत्वयोः सन्निकर्षः अस्ति एव। तथा च सम्बन्ध अनवगाहि घटस्य घटत्वस्य च निर्विकल्पकम् उत्पद्यते। तयोः संसर्गो न भासते। नैव तत्र अर्थापत्तिः सा खलु। यदि निर्विकल्पकं न स्यात् तर्हि तत्र ज्ञानस्य सप्रकारकत्वं न स्यात् इति अर्थापत्तिरुच्यते खलु तत्र, नैव वा? नैव नैव नैव। भवद्भिः प्रश्नः कृतः निर्विकल्पके घटघटत्वयोः सन्निकर्षेण वा भानं कथम् इति। निर्विकल्पकसिद्धिः पूर्वोक्त अनुमानात्। निर्विकल्पके घटविषयकत्वं कथं? सन्निकर्षबलात्। तेषाम् अर्थापत्तिर्न सा नैव अनुमानम्। निर्विकल्पकसिद्धिस्तु तेनैव अनुमानेन भवति। अनुमानेन भवति, सत्यं। समीचीनं, तदेव, तावदेव। वेङ्कटेश कुलकर्णी आचार्यः इदानीं सविषयं मण्डयति। श्रीगुरुभ्यो नमः। हरिः ओम्। पूर्वसूरीन् सर्वान् प्रणम्य अस्मद्गुरुचरणान् श्री श्री विश्वेशतीर्थश्रीचरणान् अभिवन्द्य विद्यापीठस्य कुलपतिवर्यान् श्री विश्वप्रसन्नतीर्थश्रीचरणान् अभिवन्द्य उपस्थितान् अध्यक्षवर्यान् हरिदास भट्टाचार्यान् तथा निदेशकवर्यान् नागसंपिके आचार्यान् प्रणम्य उपस्थितान् सर्वान् विदुषः अभिवन्द्य व्यासतीर्थ विरचिते तर्कताण्डवे निर्विकल्पक अंगीकारे बाधकम् इति विषयमधिकृत्य किञ्चित् वक्तुम् इच्छामि। अस्मन् मित्रवर्येण सञ्जीवाचार्येण एतावता कालेन निर्विकल्पक अंगीकारे प्रमाणं किमपि नास्ति इति स्थापितम्। तत्र यत् प्रमाणं नैयायिकैः प्रदर्शितं तत् सर्वमपि अनुपपन्नमेव इत्यपि उपपादितम्। अधुना निर्विकल्पक अंगीकारे बाधकं किमस्ति?
प्रमाणं मास्तु नाम तथापि निर्विकल्पकम् अङ्गीक्रियताम् इत्युक्तौ तत्र बाधकमप्यस्ति इति निरूप्यते श्री व्यासतीर्थ श्रीचरणे। अभावस्य ज्ञानं भवति, कदाचित् प्रत्यक्षतः अभावस्य ज्ञानं भवति। तत्र आलोकः वर्तते चेत् घटः नास्ति इति स्वयं चक्षुषा इव दृश्यते इति कृत्वा चक्षुर्ग्राह्यत्वम् अभावस्य वर्तते, अतः अभावस्य कुत्रचित् प्रत्यक्षता वर्तते। अन्धकारः वर्तते चेत् तत्र प्रत्यक्षता अभावस्य न भवितुमर्हति, अतः अनुमानेन अभावः साधनीयः भवति। घटः नास्ति योग्यत्वेऽस्ति अनुपलभ्यमानत्वात् इत्येवं रीत्या तत्र योग्यत्वेऽस्ति अनुपलभ्यमानत्वं यदा हेतु क्रियते तत्र अनुपलब्धिरूपहेतोः सिद्धिरेव न भवति। अनुपलब्धिः उपलब्ध्यभावः, उपलब्धिश्च अधुना भवता द्वेधा अङ्गीकृता, सविकल्पकत्वेन निर्विकल्पकत्वेन च। सविकल्पकस्य प्रत्यक्षता वर्तते, निर्विकल्पकस्य अतीन्द्रियत्वं वर्तते, अतः सविकल्पकं ज्ञानम् अस्ति वा न वा इति ज्ञातुं शक्यते। निर्विकल्पकं ज्ञानम् ऐन्द्रियकं न भवति इति कृत्वा तदभावः न निश्चेतुं शक्यते इति कृत्वा अनुपलब्धिरूपहेतुना अभावः साधयितुं न शक्यते इत्यनुभवति। तत्र नैयायिकाः समर्थनाय इदं वदन्ति, निर्विकल्पकाभावः सविकल्पक अभावेन अनुमातुं शक्यते। यदा सविकल्पकं नास्ति तदा निर्विकल्पकमपि न भवति इति। तत्र इदमुच्यते, सविकल्पकं यदि व्यापकं स्यात् निर्विकल्पकं प्रति तर्हि व्यापकाभावे व्याप्यस्याप्यभावः इति रीत्या सविकल्पकं नास्ति, यतः घटत्वविशिष्ट घटविषयकं ज्ञानं नोत्पन्नम्, अतः तत्प्राक् घटत्वविषयकम् अथवा घटविषयकं निर्विकल्पकं ज्ञानं नोत्पन्नम् इति वक्तव्यम् इति तेषाम् आशयः। किन्तु कारणम् अस्ति तथापि कार्यं नोत्पन्नम् इति बहुत्र दृष्टम्। दण्डः वर्तते चेदपि अरण्यस्थे दण्डे सत्यपि तत्र कार्यं नोत्पद्यते, अतः कदाचित् कारणमस्ति कार्यं नास्ति इति वक्तुं शक्यते। इति कृत्वा निर्विकल्पकमस्ति सविकल्पकं नोत्पद्यते इत्यपि वक्तुं शक्यते इति कृत्वा सविकल्पकस्य निर्विकल्पकव्यापकता एव भग्ना। अतः सविकल्पक अभावेन निर्विकल्पक अभावः अनुमातुं न शक्यते। अतः अनुपलब्धिरूपहेतोः एव असिद्धेः अभावः निश्चेतुं न शक्यते इति एकं प्रधानं बाधकं वर्तते। बाधकान्तरञ्च उच्यते, निर्विकल्पकज्ञानम् उत्पन्नं, ततः परं सविकल्पकं ज्ञानं जननीयं, तस्मिन्नेव काले निर्विकल्पकज्ञानं भूयात् इति अनुपत्ति। कुतः? निर्विकल्पकज्ञानोत्पत्त्यनन्तरमपि निर्विकल्पकज्ञानोत्पत्तौ या सामग्री सा सामग्री वर्तते एव। सामग्री सद्भावात् कार्यं जायताम्, निर्विकल्पकं ज्ञानं जायताम् इत्यापादनं क्रियते। तत्र नैयायिकेन किं समाधातव्यम्? तत्र सविकल्पकज्ञानमेव जायते, निर्विकल्पकज्ञानं न जायते। कुतः इत्युक्तौ पूर्वोत्पन्नं निर्विकल्पकज्ञानं प्रतिबन्धकम् इति वक्तव्यम्। यथा घटः जायते, ततः परं तत्र सर्वमपि वर्तते, मृद् वर्तते, कपालद्वये संयोगः वर्तते, एवं दण्डः वर्तते, चक्रं वर्तते, कुलालः वर्तते इति सामग्री सद्भावात् घटोत्पत्त्यनन्तरक्षणे पुनः घटः उत्पद्यताम् इत्यापत्तिः कथं वार्यते? तत्र घटोत्पत्तेः घटः पूर्वघटः उत्पन्नः घटः प्रतिबन्धकः इत्यङ्गीक्रियते। उत्पन्नस्य घटस्य प्रतिबन्धकत्वात् तत्र घटान्तरं नोत्पद्यते इति उच्यते। तद्वदेव अत्रापि वक्तव्यम्। पूर्वमुत्पन्नं निर्विकल्पकं ज्ञानं, ततः परं जायमानस्य निर्विकल्पकज्ञानस्य प्रतिबन्धकम्, अतः निर्विकल्पकज्ञानान्तरं न जायते, अतः निर्विकल्पकधारायाः उत्पत्तेः प्रसङ्गः नास्ति इति वक्तव्यम्। किन्तु तथा वक्तुं न शक्यते। तत्र घटोत्पत्तिस्थले तु तथा निरूपयितुं शक्यते। यतोहि घटोत्पत्तेः परं घटान्तरं समानदेशे समानकाले अव्यवहित उत्तरक्षणे घटान्तरं तया एव सामग्र्या घटान्तरं न जायते इति अनुभवसिद्धमस्ति। किन्तु अत्र ज्ञानस्थले तु धारावाहिकज्ञानम् अङ्गीकृतम्। अयं घटः अयं घटः अयं घटः इति धारावाहिकज्ञानम् अङ्गीकृतम्।
तर्हि तया एव सामग्र्या ज्ञानान्तरं जायते इति अनुभवः वर्तते इति कृत्वा तत्र पूर्वज्ञानस्य उत्तरज्ञानप्रतिबन्धकता पुनः निर्विकल्पकज्ञानं प्रति प्रतिबन्धकता इति वक्तुं न शक्यते। अतः इदं बाधकं वर्तते इति कृत्वा तत्र निर्विकल्पकज्ञानान्तरं जायताम् इत्यस्य परिहारः नास्ति। अतः इदमपि बाधकं भवति। धीमान् धीमन्तौ धीमन्तः ಅಲ್ವಾ ಸರ್ವನಾಮ ಶಬ್ದ ಅಂದ್ರೆ ಏನು ಸರ್ ಕನ್ನಡದಲ್ಲಿ ಸರ್ವನಾಮ ಶಬ್ದ ಅಂತಂದ್ರೆ ಶ್ರೀನಿಧಿ ಪ್ಯಾಟಿ ಮಹಾಶಯ ಭವತಾ ಧ್ವನಿಃ ಶ್ರೂಯತೆ ಮ್ಯೂಟ್ ಕ್ರಿಯತಾ ಶಬ್ದಗಳು ಅಂತಂದ್ರೆ ನಾಮಪದಗಳು ಅಂತಂದ್ರೆ श्रीनिधि तत्र कश्चन भाषते म्यूट् कृत्वा भाषन्तः। हलो ಏತಾವತ್ ಶಬ್ದಕ್ಕೆ ಅರ್ಥ ಹೇಳಿಕ್ಕಾಗಲ್ಲ ಏತಾವತ್ ಕಾಲ ಪರ್ಯಂತ ಹಲೋ ಇಷ್ಟು ಹಾ हलो श्रीनिधि प्याटी भवतां म्यूट् अपेक्षते। भवान् तत्र उपविश्य भाषते। इदानीम् अपादनान्तरं क्रियते। दण्डी पुरुषः इति ज्ञानम्। एतादृशज्ञानम् अपेक्षते चेत् सविकल्पकं ज्ञानम् अपेक्षते चेत् विशिष्टज्ञानार्थं विशेषणज्ञानम् अपेक्षते। तर्हि प्राक् दण्डज्ञानम् अपेक्षते इति कृत्वा तत्र दण्डत्वस्य निर्विकल्पकज्ञानं दण्डत्वविषयकं निर्विकल्पकं ज्ञानम् एवं दण्डविषयकं निर्विकल्पकं ज्ञानम् अङ्गीकर्तव्यं भवति। एवं पुरुषविषयकं ज्ञानमपि अपेक्षते। इदानीं दण्डी पुरुषः इति विशिष्टं ज्ञानम्। एतादृशविशिष्टज्ञाने विशेषणं भवति दण्डः। तर्हि दण्डस्य यत् ज्ञानं निर्विकल्पकज्ञानं वर्तते दण्डविषयकं निर्विकल्पकं ज्ञानं तदेव आदाय दण्डी पुरुषः इति ज्ञानं जायताम्। अत्र अपादनं किं क्रियते इत्युक्तौ दण्डत्व अविषयकं ज्ञानं नाम दण्डी पुरुषः इति ज्ञाने दण्डः भासते दण्डत्वं न भासते तादृश दण्डत्व अविशिष्ट दण्डविषयक ज्ञानं भवतु इति दण्डी पुरुषः इति मुण्डित दण्डविषयक ज्ञानं भवतु तादृशविशिष्टज्ञानं जायता इति आपादनम् अपि अत्र क्रियते। कुतः विशिष्टज्ञानं प्रति विशेषणज्ञानं कारणं तादृशसामग्री वर्तते ततः सामग्री सद्भावात् कार्यं जायता। तथा च दण्डत्व अविषयकं दण्डविशिष्टपुरुषविषयकं ज्ञानं जायता इति आपादनम्। अपि च आपादनान्तरं वर्तते। इदानीं दण्डेन सन्निकर्षः वर्तते पुरुषेण सन्निकर्षः वर्तते। अतः एतादृशविशिष्टज्ञानात् प्राक् दण्डविषयकं ज्ञानं विशेषणविषयकं ज्ञानं निर्विकल्पकं ज्ञानम् अङ्गीक्रियते विशेष्यविषयकं निर्विकल्पकं ज्ञानम् अङ्गीक्रियते। एवमेव सन्निकर्षविषयकं सम्बन्धविषयकं दण्डपुरुषयोः यः सम्बन्धः संयोगः अन्यत्र समवायः तादृश संयोगादिविषयक निर्विकल्पकज्ञानं कुतः नाङ्गीक्रियते तदपि अङ्गीक्रियताम् इत्यपि आपादनं क्रियते। इदमपि अत्र बाधकं इति उच्यते। इतोपि निर्विकल्पकज्ञान अङ्गीकारे बाधकं वर्तते। ज्ञानकार्याणि अनेकानि दृष्टानि व्यवहारः शब्दप्रयोगरूपः व्यवहारः। एवं ज्ञानेन इच्छा भवति जानाति इच्छति यतते अतः ज्ञानेन इच्छा भवति। एवं ज्ञानेन संस्कारः जायते स्मृतिकारणीभूतः संस्कारः ज्ञानेन जायते। इमानि सर्वाण्यपि ज्ञानकार्याणि दृष्टानि। किन्तु निर्विकल्पकेन ज्ञानेन एतेषु अन्यतमपि कार्यं न जायते। अतः निर्विकल्पकं ज्ञानमेव न भवितुम् अर्हति। तर्हि एवम् अनुमानं वक्तुं शक्यते विमतं न ज्ञानं यावज्ञानकार्य अजनकत्वात् इति अनुमातुं शक्यते। यावज्ञानकार्य अजनकस्य संयोगादेः यथा ज्ञानत्वं नास्ति एवमेव निर्विकल्पकस्यापि यावज्ञानकार्य अजनकत्वात् ज्ञानत्वं नास्ति इति अनुमातुं शक्यते। इदमपि निर्विकल्पक अङ्गीकारे बाधकम्। बाधकान्तरमपि अस्ति विमतं न ज्ञानं ज्ञानत्वव्याप्य यावद्धर्म शून्यत्वात्। ज्ञानत्वव्याप्यधर्माः नाम प्रमात्वं भ्रमत्वं वा
निर्विकल्पके प्रमात्ममपि नास्ति भ्रमत्वमपि नास्ति। प्रमात्वं नास्ति कुतः? पदार्थनिश्चयः तेन न भवति, अतः प्रमात्वं नास्ति। अपि च निष्प्रकारकप्रमा नाङ्गीकृता, अतः प्रमात्वं नास्ति इति कृत्वा निर्विकल्पकस्य प्रमात्वं नास्ति भ्रमत्वमपि नास्ति इति कृत्वा तस्य ज्ञानत्वमेव न भवितुम् अर्हति इत्यपि वक्तुं शक्यते। एवं निर्विकल्पकज्ञान अङ्गीकारे अनेकानि बाधकानि उपन्यस्तानि। निर्विकल्पकं नास्ति इत्यत्र किमपि प्रमाणं नास्ति इति शङ्कायां व्यासतीर्थश्रीचरणैः निर्विकल्पक अभावे प्रमाणानि वर्तन्ते इति अनुमानानि अत्र प्रमाणतया निर्दिश्यन्ते। तत्र ज्ञानत्वाश्रयः न सविकल्पकत्वावच्छिन्न भिन्नः ज्ञानत्वात् दण्डी इति ज्ञानवत् इति एकम् अनुमानम्। दण्डी इति ज्ञाने ज्ञानत्वमस्ति, सविकल्पकत्वावच्छिन्न भेदः नास्ति। इदं सविकल्पकं न इत्याकारकभेदः तत्र न भवितुमर्हति। तद्वदेव विमते सविकल्पकत्वावच्छिन्न भेदः नास्ति इति कृत्वा तत्र सविकल्पकत्वमेव सिद्ध्यति, निर्विकल्पकत्वं नास्ति इति। निर्विकल्पकज्ञानमेव नास्ति इति अनेन अनुमानेन सिद्ध्यति। एवम् अनेकानि अनुमानानि तत्र प्रदर्शितानि। चरममेकम् अनुमानं वदामि। अपरोक्षत्वं विशिष्टज्ञानत्व व्याप्यं ज्ञानविभाजकधर्मत्वात् परोक्षत्ववत्। परोक्षत्वम् अनुमितौ वर्तते, तत्र ज्ञानविभाजकधर्मत्वमस्ति, अनुमितित्वं वर्तते। तत्र साध्यमपि वर्तते, विशिष्टज्ञानत्व व्याप्यत्वमपि वर्तते। एवं पक्षेपि ज्ञानविभाजकधर्मत्वं वर्तते इति कृत्वा विशिष्टज्ञानत्व व्याप्यत्वं वर्तते इत्येवं रीत्या तत्र विशिष्टज्ञानत्वं व्यापकम् अपरोक्षत्वं च व्याप्यं, तर्हि तत्र विषय निर्विकल्पकत्वम् इति प्रकारः न भवितुमर्हति इति। एवं रीत्या निर्विकल्पक अभावे अनेकानि अनुमानान्यपि प्रमाणानि भवन्ति इत्येवं रीत्या निर्विकल्पक अङ्गीकारे बाधकानि सन्ति, निर्विकल्पक अभावे प्रमाणानि सन्ति, निर्विकल्पके प्रमाणानि न सन्ति इत्येवं रीत्या निर्विकल्पकं कथमपि न सिद्ध्यति इति तर्कताण्डवे श्री व्यासतीर्थश्रीचरणैः समर्थितम्। तत्रत्यः कश्चन भागः मया अनुक्तः, दोषाः ज्येष्ठैः मार्जन्ताम् इति सम्प्रार्थ्य वाग्व्यापारात् विरमामि। आचार्येभ्यः वेङ्कटेश आचार्येभ्यः धन्यवादान् समर्पयामि। इदानीं वयं धन्याः। इदानीं पूज्याः महामहोपाध्यायाः हरिदास आचार्याः विषयमण्डलं कृत्वा अस्मान् तोषयन्ति। अस्मिन् विषये अपि प्रश्नः अस्ति। पृच्छन्तु। तत्र यावज्ज्ञानकार्य अजनकत्वं हेतुकृतं खलु तस्य ज्ञानत्वाभावे, एवम् एवं ज्ञानान्तरजनकत्वम् अस्ति खलु? ज्ञानं ज्ञानकार्यं न, ज्ञानकार्यं किं भवति? इच्छादिकं भवति। अधिकं भवति, यद्यपि तत्र विशेषणज्ञानस्य निर्विकल्पकज्ञानस्य यदा कारणत्वम् अङ्गीक्रियते तदा अङ्गीक्रियते एव ज्ञानान्तरजनकत्वमपि कारणत्वादेव। इदानीं सन्दिग्धमेव वर्तते किल, न निश्चितं किल। एवं वा? निर्विकल्पकज्ञानं ज्ञानजनकं, निर्विकल्पकज्ञानमेव न सिद्धं किल। ज्ञानकार्याणि कानि भवन्ति? इच्छा भवति, संस्कारः भवति, अङ्गीक्रियते मया। तत्र ज्ञानान्तरजनकत्वम् अस्ति इति कृत्वैव तत्र ज्ञानं प्रत्यक्षादिकरणकं भवति, एवं किल। विशिष्टज्ञानं कारणम्। व्यवसायः कारणमिति ज्ञानकार्येषु अन्यवसायोपि अन्तर्भवति, तस्य कारणं तु ज्ञानमेव भवति। समीचीनं कल्कूर महोदयः। भवतु नाम तत्र विषयत्वेन कारणं व्यवसायः नुव्यवसायं प्रति विषयत्वेन कारणं न तु ज्ञानत्वेन।
तथापि तत्र हेतुः कः? यावज्ज्ञानकार्य अजनकत्वादिति वर्तते खलु, यावद् जानत्वेन ज्ञानकार्यजन्यत्वं, जानत्वेन ज्ञानकार्यं संस्कारादिकं तज्जनकत्वमस्ति। निर्विकल्पकज्ञानस्य संस्कारजनकत्वमपि नास्ति वा? नास्ति नास्ति नास्ति, तदेव। द्वितीये च अनुमाने ज्ञानव्याप्यधर्मशून्यत्वादिति हेतुः वर्तते खलु। ज्ञानव्याप्यधर्मशून्यत्वात् निर्विकल्पस्य ज्ञानत्वमेव न स्यात्, तर्हि ईश्वरप्रमायाः अपि ईश्वरज्ञानस्यापि ज्ञानत्वं न स्यात् इति वक्तुं शक्यते खलु। कुतः? ज्ञानत्वव्याप्ते अपरोक्षत्वमस्ति तत्र। ज्ञानत्वव्याप्ति यावत् धर्मशून्यत्वादिति वक्तव्यम्। सत्यं समीचीनम्। अन्तिमः प्रश्नः, सिद्धान्ते तावत् विशिष्टज्ञानं प्रति विशेषणज्ञानस्य कारणत्वम् अङ्गीक्रियते खलु एव? तत्र कथमस्ति, कदाचित् मम विशेषयोः युगपत् सन्निकर्षः भवति। अहं समापयामि। मम प्रश्नः अयं, तत्र निर्विकल्पज्ञान अनङ्गीकारे या अनवस्थितिः उद्भाविता नैयायिकैः, तस्याः अनवस्थितेः सिद्धान्ते कः समाधानः? एवमेवमेवं समाधानम् उच्यते तत्र व्यासतीर्थश्रीचरणे एवं समाहितं। तत्र दण्डेन एवं पुरुषेण एवं सन्निकर्षः भवति, दण्डेन पुरुषेण सन्निकर्षः भवति। अत्र गौः इति स्वीक्रियते, गोत्वेन गवा च सन्निकर्षः भवति। तत्र असंसर्गः न भाति, तत्काले युगपदे विशिष्टज्ञानं जायते। तत्र विशेषणज्ञानं प्रथमतः भूत्वा अनन्तरं विशिष्टज्ञानं जायते इति नियमः नास्ति। समीचीनं। यत प्रत्यक्षे तु अयं नियमः स्यादपि, अनुमित्यादौ तु युगपत् सन्निकर्षः न भवत्येव खलु। सम्यक्, तत्र अङ्गीक्रियते एव, किन्तु निर्विकल्पज्ञानं तु न सिद्ध्यति किल। इदानीं निर्विकल्पज्ञानम् इत्युक्तौ प्रत्यक्षस्थले एव अङ्गीक्रियते नैयायिकेन। अन्यत्र तु निर्विकल्पज्ञानं नैव अङ्गीकृतं, प्रत्यक्षे एव निर्विकल्पकं ज्ञानम् अङ्गीकृतं। तत्र तु एवं स्थितिः वर्तते, सन्निकर्षबलात् असंसर्ग अग्रहबलाच्च युगपदे विशिष्टं ज्ञानं जायते। प्रथमतः विशेषणज्ञानं, ततः परं विशिष्टज्ञानम् इति नास्ति। संसर्गज्ञानमपि झटित्येव भवति विशेषणविशेषयोः। कुतः? असंसर्ग अग्रहः प्रतिबन्धकं नास्ति। असंसर्ग अग्रहः प्रतिबन्धकः भवति, प्रतिबन्धकः नास्ति इति कृत्वा विशिष्टज्ञानं युगपदेव जायते। तथा च नानवस्थितिः। एवम्, अनवस्थेः अवसरः नास्ति। विशिष्टज्ञानस्य विशेषज्ञानं कारणं भवत्येव सामान्यतः नास्ति इति अङ्गीकृतं सिद्धान्तेऽपि। एवम् अधुना प्रदर्शितं किल। विशिष्टप्रत्यक्षं कुत्रचित् भवति, तत्र प्राग् विशेषणज्ञानं भवति। इदानीं नैयायिकानामपि आपादनं कृतं किल, अभावद्भूतलं घटाभावद्भूतलम् इत्यत्र प्रथमतः विशेषणज्ञानं नास्ति इति व्यभिचारः प्रदर्शितः। एतादृश व्यभिचारः तेनापि अङ्गीकृतः। क्वचित् स्थलेषु अनुमित्यादिस्थलेषु च तर्हि नियमः नास्ति इति आगतः। नियमः नास्ति इति। एवं नियमः नास्ति इति आगतः। आचार्याः, अत्र किञ्चित् वक्तव्यमस्ति। पूर्वोक्तरीत्या प्रथमप्रबन्धे एवं प्रस्तुतमासीत्, अनिमितौ वन्नित्वविशिष्टवन्यज्ञानम् अन्यथा सिद्धं, व्याप्तिज्ञानम् अनिमितिजनकम्, व्याप्तिज्ञानार्थं साध्यज्ञानम् आवश्यकम्, तथा च विशेषणज्ञानजन्यत्वम् अनुमितोऽपि नास्ति इति व्यासतीर्थश्रीचरणानां वादः। किन्तु साध्य अप्रसिद्धे अनुमितिदोषत्वम् अस्ति वा न वा इति विप्रतिपत्तिः अस्त्येव। सत्यं सत्यं, साध्यप्रसिद्धिः किमर्थम् अपेक्षिता? व्याप्तिज्ञानार्थं। सत्यं। प्रतिषेधाकारबुद्धिरनिवारणादित्यादि टीकावाक्यं भवत्येव खलु। सत्यं सत्यं, परन्तु अन्यथा सिद्ध अनुमितिं प्रति हेतुत्वं नास्ति तस्य। तथा च विशेषणज्ञानस्य विशिष्टज्ञानं प्रति कारणत्वम् इति तु नास्ति, किन्तु विशेषणज्ञानं क्वचित् विशिष्टज्ञानं प्रति कारणमपि भवेत्। नैव प्रयोजकं तत्, जनकजनकम्, अन्यथा सिद्धमित्येव। सत्यम्। अस्तु, तावदेव। श्रीकृष्णाय नमः। श्रीगुरुभ्यो नमः। उभाभ्यां प्रत्येकं विषयद्वयं स्वीकृत्य प्रथमप्रबन्धः निर्विकल्पके साधकाभावोक्तिः, विशिष्टज्ञानं प्रति विशेषणज्ञानं कारणं,
इत्यादिकं यत्साधकम् उक्तं नैयायिकैः तन्नयुज्यते इति तत्र आहत्य विषयद्वयं समर्थनद्वयं प्रतिपादितम्। द्वितीय प्रबन्धे निर्विकल्पकाङ्गीकारे बाधकम् आहत्य अष्टबाधकानि उपन्यस्तानि संक्षेपेण। अहमत्र उभयत्रापि एकैकं विषयं स्वीकृत्य किञ्चित् विमर्शं कर्तुं प्रयते। ततः प्राक् निर्विकल्पक कल्पना यद्यपि न केवलं नैयायिकानां सांख्याः प्रथमेन्द्रियसन्निकर्षात् किञ्चित् सम्मुग्धं ज्ञानमुत्पद्यते तन्निर्विकल्पकम् इति वदन्ति। एवं मीमांसकमते विशिष्टाद्वैतसिद्धान्ते निर्विकल्पकज्ञानस्य उल्लेखः अस्ति। बौद्धापि निर्विकल्पकं ज्ञानं प्रमाणं सविकल्पकं सर्वम् अप्रमाणम् इति संगिरन्ति। परन्तु अत्र सर्वत्र प्राचीनन्यायेपि न्यायसूत्रे इन्द्रियार्थसन्निकर्षोत्पन्नम् अव्यपदेश्यम् इति तस्मिन् सूत्रे अव्यपदेश्यपदेन निर्विकल्पकं सूचितम् इति केचन व्याख्यानं करिष्यन्ति। व्यवसायात्मकम् इत्यनेन सविकल्पकम् अव्यपदेश्यम् इत्यनेन निर्विकल्पकम् उक्तम् इति। परन्तु नात्र सर्वेषां व्याख्यातॄणाम् ऐकमत्यम्। अव्यपदेश्यम् इत्यस्य अयमर्थः व्यपदेशकारणं न भवति इत्यर्थकरणे तेन निर्विकल्पकम् इत्यर्थः सिद्ध्यति। यतः निर्विकल्पकज्ञानानन्तरं शब्दप्रयोगः कर्तुं नैव शक्यते। परन्तु अव्यपदेश्यमित्यस्य अर्थः बहुभिः एवम् उक्तः शब्दाविषयकम् इति। अयं गौः इति गोशब्दः जाने भासते इति केषाञ्चित् यन्मतम् अस्ति तन्न युक्तम् अव्यपदेश्यम् इति पदेन सूत्रकारः निराकरोति इति जयन्तभट्टः एवं व्याख्याति। एवञ्च प्राचीन न्यायेषु प्रायः निष्प्रकारकं किञ्चित् ज्ञानं नैव अङ्गीकृतम्। श्री जयतीर्थ श्रीचरणैः इदमिति अधिष्ठानज्ञानं निर्विकल्पकम् इति सुधायां क्वचिदस्ति पञ्चाख्यातिवादे। इदमिति ज्ञानं निर्विकल्पकं कथं भवेत्? यतः इदं त्वं प्रकारतया भासते किञ्चित् प्रकारकं तत्। अतः निर्विकल्पकमित्यस्य व्याख्यानं व्याख्यातृभिः कृतमस्ति असाधारणधर्म अप्रकारकम् इति। एवञ्च निर्विकल्पकशब्दस्य तत्तद्गत असाधारणधर्मः यत्र न भासते इदं किञ्चित् इति यज्ञानं प्रथमेन्द्रियसन्निकर्षात् जायते तन्निर्विकल्पकम् इति प्रायः प्राचीनन्यायेषु भासर्वज्ञं विना प्राचीनन्यायेषु ईदृशी कल्पना श्रूयते। मीमांसायामपि इयं गौः इति ज्ञानात् पूर्वं बालस्य इन्द्रियसंयोगे किञ्चिदिदम् इति ज्ञानं जायते तन्निर्विकल्पकम् इति प्रायः दर्शनान्तरेषु एवं व्यवस्था अस्ति। परन्तु निर्विकल्पकमित्यस्य निष्प्रकारकम् इत्यर्थः मणिग्रन्थे तत्र गङ्गेशोपाध्यायेन स्पष्टं विलिखितमस्ति। निष्प्रकारकं ज्ञानं निर्विकल्पकम्। अत एव तत्र प्रकारताख्यविषयता विशेष्यताख्यविषयता संसर्गताख्यविषयता नास्ति, तुरीयविषयता अङ्गीक्रियते ज्ञानत्वसिद्ध्यर्थम् इति मणिग्रन्थे सुष्ठु प्रतिपादितमस्ति। एवञ्च
ईदृशं निर्विकल्पकम् आवश्यकं वा तदपि नैयायिकैः परोक्षज्ञानं निर्विकल्पकं कुत्रापि नाङ्गीकृतम्। यतः शब्दात् किल शब्दबोधः जायते, परोक्षज्ञानं जायते। शब्दः जात्याकृते विशिष्टव्यक्तौ शक्तः, अतः विशिष्टज्ञानमेव शब्दात् जायते। अनमितिरपि साध्यतावच्छेदक विशिष्ट साध्यवत्ता ज्ञानं जनयति। यतः हेतुव्यापकं भवति साध्यतावच्छेदक विशिष्ट साध्यम्, अतः हेतुज्ञानेन अर्थात् परामर्शेण विशिष्ट परोक्षज्ञानम् अनुमितिरेव जायते। ताच अनुमितिर्वा भवतु शाब्दबोधो वा भवतु तत्सर्वं सविकल्पकमेव भवति। प्रत्यक्षमात्रे निर्विकल्पकं किञ्चित् अङ्गीकृतम्। इदं तु विचारणीयम्। प्रत्यक्षे एतादृश विलक्षणज्ञानाङ्गीकारे किम् अनिवार्यं किञ्चित् कारणमस्ति न वा इति। तदर्थम् अनुमानं प्रदर्शितं। विशिष्टज्ञानं प्रति विशेषणज्ञानं कारणम् अनुमितो दृष्टम्। एवम् अलौकिकसन्निकर्ष जन्य सुरभिचन्दनखण्डः इति विशिष्टज्ञाने पूर्वं सौरभ्यज्ञानं हेतुत्वेन दृष्टम् इति उदाहरणं ददाति मणिकारः। तथा च यद्विशेषयोः इति न्यायेन प्रत्यक्षेपि विशिष्टज्ञानं प्रति विशेषणज्ञानं कारणमित्यङ्गीकर्तव्यं भवति इति मणिकारस्य प्रतिपादनम्। परन्तु एतद् अनुमानं मणिव्याख्यानकारेण रुचिदत्तमिश्रेण विमृष्टमस्ति। अनुमितिः न विशिष्टज्ञानं, विशिष्टवैशिष्ट्यावगाहिज्ञानं तत्। विशिष्टवैशिष्ट्यावगाहिज्ञानं प्रति विशेषणतावच्छेदकप्रकारकज्ञानं कारणम्। परन्तु गौः इति ज्ञानं न विशिष्टवैशिष्ट्यावगाहि। अतः तत्र विशिष्टवैशिष्ट्यावगाहिज्ञानं प्रति विशेषणतावच्छेदकप्रकारकं ज्ञानं कारणं। गौः इति ज्ञाने विशेषणतावच्छेदकं किमपि नास्ति। तस्मात् तत्र विशेषणतावच्छेदकप्रकारकज्ञानस्य प्रसक्तिरेव नास्ति। तर्हि विशिष्टज्ञानं प्रति विशेषणज्ञानं कारणमिति कुत्र कृतं? सुरभिचन्दनखण्डः इत्यत्रापि सौरभ्यज्ञानं विशेषणज्ञानत्वेन नैव उपयुज्यते, किन्तु सन्निकर्षत्वेन, ज्ञानलक्षणात् सन्निकर्षः। एवञ्च विशिष्टज्ञानं प्रति विशेषणज्ञानं कारणम् इति न कुत्रापि कृतं। विपरीतमेव विशिष्टज्ञानं प्रति विशेषणज्ञानं कारणं नैव भवति इत्येव कृतं। कुत्र व्यासतीर्थश्रीमच्चरणैः प्रदर्शितमस्ति, मणिकारोऽपि स्वीकृतवान्, घटाभाववद्भूतलम्। अत्र भूतले विशेषणं भवति घटाभावः। पूर्वं घटाभावस्य ज्ञानं न भवति। तत्र मणिकारेण एवं कारणमुक्तमस्ति, विशिष्टज्ञान सामग्र्यभावे एव विशिष्टज्ञान अनुत्पत्तिः। घटाभाववद्भूतलम् इति ज्ञानोत्पत्त्यर्थम् सद्भ्याम् अधिकरणप्रतियोगिभ्याम् अभावो निरूप्यते इति न्यायेन अभावज्ञानं प्रति अधिकरणज्ञानम् अभावज्ञानं च कारणं, प्रतियोगिज्ञानं च कारणं। प्रतियोगिज्ञानम् अधिकरणज्ञानं चेदा वर्तते तदानीं विशिष्टज्ञान सामग्री सद्भावात् अभावस्य निर्विकल्पकं विनापि घटाभाववद्भूतलम् इति ज्ञानं जायते। तथा च विशिष्टज्ञानं प्रति विशेषणज्ञानस्य कारणत्वं तत्र भग्नम् इत्याक्षिप्य मणिकारः एवं समाधानं ब्रवीति, भूतले घटाभावः इति ज्ञानानन्तरमेव घटाभाववद्भूतलमिति ज्ञानं जायते। भूतले घटाभावः इति ज्ञाने घटाभावः विशेष्यः। तत्र विशिष्टज्ञानं प्रति विशेषणज्ञानं कारणम् इति न्यायेन
अभावज्ञानस्य प्राथम्यं नापेक्षितम्। अतः भूतले घटाभावः इति ज्ञाने विशेष्यतया यदा घटाभावज्ञानं तथा च विशेषणज्ञानसद्भावात् घटाभाववद्भूतलम् इति विशिष्टज्ञानमुत्पद्यते। तस्मात् तत्र न व्यभिचारः। परन्तु अत्र आलोचनीयमस्ति, समेषां भूतले घटाभावः इति ज्ञानानन्तरमेव घटाभावोद्भूतलम् इति ज्ञानं भवति वा इति। स्वनियमपरिरक्षणार्थम् एवं कल्पनीयं, न तु अयं क्रमः अनुभवसिद्धः। चक्षुषः उन्मीलनसमनन्तरम् अधिकरणप्रतियोगिज्ञाने सति घटाभावोद्भूतलं भूतले घटो नास्ति इत्यादि बुद्धयः जायन्ते एव। तस्मात् इदं समाधानं समालोचनीयं भवति। इतः परम् अभावज्ञानं प्रति, अभाव नास्ति घटाभावः इति ज्ञानं प्रति तत्र विशेषणं भवति अभावत्वं। यथा गौः इति ज्ञाने गोत्वं विशेषणं, गोत्वज्ञानं प्रथमम् अपेक्षितं, तद्वत् अभावः नास्ति घटाभावः इति ज्ञाने विशेषणम् अभावत्वम्। अभावत्वस्य पूर्वं निर्विकल्पकं विशेषणज्ञानम् आवश्यकं वा? नैयायिकाः वदन्ति न, यतः भावभिन्नत्वम् अभावत्वम्। तर्हि भावज्ञाने एव अभावत्वज्ञानं स्यात्, तर्हि अन्योन्याश्रयः स्यात्। इदं सर्वं दिनकर्यामेव प्रतिपादितमस्ति। एवञ्च अभावज्ञानं प्रति अभावत्वनिर्विकल्पकज्ञानं न कारणम्। तथा च तत्र व्यभिचारो जातः। तत्र समाधानं नैयायिकानां तद्भिन्नत्वं निवेश्यताम्। अभावत्वविशिष्ट अभावज्ञान भिन्न विशिष्टज्ञानं प्रति विशेषणज्ञानं कारणम् इत्येवं क्वचित् व्यभिचारः नैयायिकैरपि अवश्यम् अङ्गीकर्तव्यः। एवं सति किमर्थम् अनेन कार्यकारणभावेन प्रत्यक्षे पूर्वोक्तरीत्या घटस्य सन्निकर्षोऽस्ति, घटत्वेन च सन्निकर्षोऽस्ति, असंसर्गग्रहः प्रतिबन्धकः नास्ति, चक्षुषः उन्मीलनसमनन्तरमेव अयं घटः इति घटत्वविशिष्टघटज्ञानं भवतीति अनुभवसिद्धं किमर्थम् अपलप्यते? केवलं विशिष्टज्ञानं प्रति विशेष्यज्ञानं कारणम् इति न्यायम् अवलम्ब्य किल निर्विकल्पकमत्र साध्यते। तस्य व्यभिचारः भवद्भिरेव दृष्टः, क्वचिच्च यथा कथञ्चित् समाहितं घटाभावोद्भूतलमित्यत्र। तथा च किमर्थमयम् आग्रहः? अतः निर्विकल्पके परोक्तं प्रमाणं नैव सङ्गच्छते। तत्र एवं यदि विशिष्टज्ञानं नाम वन्यमानिति अनिमितिं प्रति वन्नित्वविशिष्टज्ञानं यथा कारणं पक्षज्ञानमपि कारणं, तथा च विशेष्यज्ञानं च कारणं भवतु इत्यापादितं व्यासतीर्थैः तर्कताण्डवे। रुचिदत्तेनापि प्रकाशे ग्रन्थे एवमेव आक्षिप्तम्। अनुमितो यद्यपि विशेषणज्ञानवत् विशेष्यस्य पक्षस्य ज्ञानमपि कारणं दृष्टम्, अतः अत्रापि स्यात्। पश्यन्तु, नैयायिकानां मतेपि अयं घटः इति घटत्वविशिष्टज्ञानात् पूर्वं घटत्वं घटश्च निर्विकल्पके भासेति। सन्निकर्षसद्भावात् घटबानं न प्रतिरोद्धुं शक्यं, घटोऽपि भासते। अथापि विशेष्यज्ञानं न कारणं, तस्मात् घटज्ञानत्वेन तत्कारणं न भवति। घटत्वज्ञानत्वेन तथा च विशिष्टज्ञानं प्रति विशेषणज्ञानमेव कारणं, न विशेष्यज्ञानं कारणं।
किमर्थम् अनुमितिः किल भवतां पुरतः दृष्टान्तः तत्र विशेष्यज्ञानमपि कारणं भवति अत्रापि कल्प्यतां विशेष्यज्ञानम् अस्ति कारणमिति कल्प्यतां पूर्ववृत्तित्वं कृप्तम् अनन्यथा सिद्धत्वं कल्प्यताम् अनुमितिं दृष्टान्तीकृत्य अयमाक्षेपः मणिव्याख्याने एव कृतः अस्ति व्यासतीर्थैरपि अयम् आक्षेपः कृतः प्रायः उभौ समकालीनौ षोडशे शतमाने आरम्भे उभौ आस्ताम् तस्मात् नैयायिकैरपि कैश्चिद्भिः अत्र दृष्टिर्दत्ता इतः दिनकर्यां नवीनन्याये काचन युक्तिः निर्विकल्पकाङ्गीकारे प्रदर्शिता अस्ति चक्षुर्निमीलनानन्तरं घटस्य कदाचित् अयं घटः इति घटत्वेन ज्ञानं भवति कदाचित् इदं द्रव्यम् इति द्रव्यत्वेन ज्ञानं भवति अत्र नियामकं किम् घटः कदाचित् घटत्वेन ज्ञायते कदाचित् द्रव्यत्वेन ज्ञायते अत्र नियामकं किम् निर्विकल्पकाङ्गीकारे तु नियामकं वक्तुं शक्यते पूर्वं घटत्वनिर्विकल्पकमस्ति चेत् अयं घटः इति विशिष्टज्ञानं जायते पूर्वं द्रव्यत्वनिर्विकल्पकमस्ति चेत् इदं द्रव्यमिति ज्ञानं जायते इत्येवं जातिविषयकनिर्विकल्पकज्ञानम् अवश्यम् अङ्गीकर्तव्यम् इति प्रतिपाद्य रामरुद्रेण खण्डितमस्ति अरे प्रथमं द्रव्यत्वज्ञानं जातं चेत् द्रव्यं घटः इति इदं द्रव्यमिति ज्ञानं जायते प्रथमं द्रव्यत्वज्ञानं जातम् इत्यत्र नियामकं किम् प्रथमं घटत्वज्ञानमस्ति चेत् घटोऽयम् इति ज्ञानं जायते प्रथमं घटत्वज्ञानम् इत्यत्रैव नियामकं किम् एवञ्च तत्र यथा समाधीयते तथा अयं घटः इति ज्ञानं कथम् इदं द्रव्यमिति ज्ञानं कथम् इत्यत्रैव समाधीयताम् तस्मात् निर्विकल्पकाङ्गीकारे इयं युक्तिः अनिवार्या न भवति तस्मात् निर्विकल्पके प्रमाणं नास्ति इति नैयायिकैरेव नवीनैः विमृष्टमस्ति इतः पश्यतु गच्छता कारणतः तत्र केशवमिश्रः तर्कभाषायाम् एवं वदति सः त्रयोदशे शतमाने आसीत् व्यासतीर्थचरणात् पूर्वं सः किं करोति नवीनन्याये प्राचीन इन्द्रियार्थसन्निकर्षकरणम् इन्द्रियं करणमिति केषाञ्चित् पक्षः सन्निकर्षप्राधान्यविवक्षया सन्निकर्षप्रत्यक्षम् तर्हि व्यापारः कः इन्द्रियसन्निकर्षो जातः घटेन घटत्वनिर्विकल्पकं जातं ततः घटसविकल्पकज्ञानं जातं सविकल्पकज्ञानं फलं निर्विकल्पकज्ञानं व्यापारः सन्निकर्षः करणं प्रत्यक्षम् एवञ्च निर्विकल्पकस्य परामर्शवत् मध्ये व्यापारत्वम् अङ्गीकृतम् तत्र तर्कभाषायां केशवमिश्रेण चिन्त्यतामत्र सन्निकर्षेण यथा सविकल्पकं जायते निर्विकल्पकमपि जायते निर्विकल्पकज्ञानजनने सन्निकर्षस्य करणस्य व्यापारः कः कोऽपि व्यापारो नास्ति विना व्यापारे निर्विकल्पकं जनयति सविकल्पकं कुतो न जनयेत् एवं निर्विकल्पकस्य गच्छता कालेन प्राधान्यं येभिः प्रतिपादितम् अन्ते गत्वा पुनः स्वयमेव निर्विकल्पकज्ञानं खण्डितमस्ति एवं निर्विकल्पकसाधनविषये यदत्र प्रथमप्रबन्धे प्रस्तुतं तद्विषये किञ्चित् उक्तं मया एतावत्पर्यन्तम् इतः तत्र बाधकमुक्तं तत्र वेङ्कटेशकुलकर्णिमहाभागेन तत्र अष्टबाधकानि उक्तानि तत्र द्वितीयबाधकं किञ्चित् अहं विचारयामि यदि
घटः इति सविकल्पकज्ञानात् पूर्वं निर्विकल्पकम् अङ्गीक्रियते तर्हि निर्विकल्पकसामग्रीसद्भावात् निर्विकल्पकधारा अङ्गीकार्या स्यात्। तत्र प्रतिबन्धकं निर्विकल्पकं वक्तुं न शक्यते इति धारा अङ्गीकार्या स्यात्। परन्तु इदं किञ्चित् विवेचनीयमस्ति। मणिकारः एवमाह चक्षुस् उन्मीलनसमनन्तरं विशिष्टज्ञानं कुतो न जायते सविकल्पकसामग्री अभावात्। यदा निर्विकल्पकं जातं विशेषणज्ञानरूप सविकल्पकसामग्री सम्पन्ना। एवञ्च पुनः निर्विकल्पकं कुतो न जायते इति प्रश्नस्य इदमुत्तरं सविकल्पकज्ञानसामग्री प्रतिबन्धिका। यावत्पर्यन्तं निर्विकल्पकं न जातं तावत्पर्यन्तं सविकल्पकज्ञानसामग्री विशिष्टज्ञानसामग्री न सम्पन्ना। यदा निर्विकल्पकं जातं तदा सविकल्पकज्ञानसामग्री सम्पन्ना। सैव निर्विकल्पकजनने पुनः निर्विकल्पकस्य उत्पत्तौ प्रतिबन्धिका इति यद्यपि वक्तुं शक्यते। निर्विकल्पकधारा अनुवर्तताम् इत्याक्षेपस्य नास्ति अवकाशः। परन्तु एवं समाधातुं नैव शक्यते। सिद्धे हि निर्विकल्पकस्य कारणत्वे विशेषणज्ञानस्य कारणत्वे विशेषणज्ञानरूप सामग्री विरहात् विशिष्टज्ञानं नोत्पन्नम् इति वक्तुं शक्येत। परन्तु सविकल्पकं प्रति निर्विकल्पकस्य कारणत्वमेव एतावता न सिद्धम्। तथा च सामग्र्यभावात् एतावत्पर्यन्तं सविकल्पकं न जातम् इति वक्तुं न शक्यते। निर्विकल्पकस्य कारणत्वं न सिद्धम्। अतः निर्विकल्पकं चेत् ज्ञानम् अङ्गीक्रियते तर्हि तद्धारा परंपरा स्यादिति आक्षेपः व्यासतीर्थैः कृतः सुष्ठु शोभते। अपरञ्च अत्र विवेचनीयमस्ति दण्डी पुरुषः इत्यत्र पुरुषे दण्डः विशेषणम्। तत्र दण्डत्वदण्डयोः निर्विकल्पकं दण्डज्ञानार्थम् अङ्गीकर्तव्यम्। एवञ्च दण्डत्व निर्विकल्पकात् मुण्डित दण्डत्व विषयक दण्डी दण्डत्वम् अविषयीकृत्य दण्डी इति ज्ञानं जायताम् इत्यापादितम् व्यासतीर्थश्रीमच्चरणैः तर्कताण्डवे। परन्तु एवम् आपादयितुं शक्यते वा? पश्यतु, दण्डी इति ज्ञानं न केवलं विशिष्टज्ञानं, विशिष्टवैशिष्ट्यावगाहि ज्ञानं। दण्डत्वविशिष्टदण्डस्य वैशिष्ट्यं पुरुषे भासते। एवं तर्हि एतादृशज्ञानं प्रति विशेषणतावच्छेदकप्रकारकज्ञानं कारणं, दण्डत्वप्रकारक अयं दण्डः इति ज्ञानमेव कारणं, ज्ञानमपि कारणम्। अयं दण्डः इति ज्ञानं प्रति दण्डत्वदण्डयोः निर्विकल्पकं ज्ञानं कारणमास्ताम्। परन्तु अयं दण्डः इति ज्ञानं दण्डी इति ज्ञानं प्रति कारणम्। अयं दण्डः इति ज्ञाने च विशेषणतावच्छेदकप्रकारकज्ञाने च दण्डे दण्डत्वं प्रकारतया भासते। तथा च दण्डी इति ज्ञानं कथं मुण्डित्वदण्डविषयकं स्यादिति आपादयितुं शक्यते इति तु चिन्तनीयमस्ति। अतः अयमाक्षेपः पुनः समालोचनीयः इत्येवं नैयायिक मूर्धन्येन नवीनन्याय प्रवर्तकेन मणिकारेण महता प्रबन्धेन प्रयत्नेन अखण्ड्यः मणिकारः निर्विकल्पकं यत् साधितं तत् सूक्ष्मेक्षिकया समीक्ष्य द्वेधा प्रमाणमपि नास्ति बाधकमप्यस्ति इति सुष्ठु विमृष्टं
व्यासतीर्थश्रीमच्चरणैः स्वीये तर्कताण्डवे तमिमं विषयम् अधिकृत्य यद्यपि न्यायशास्त्रे अयम् अत्यन्तं सूक्ष्मः विषयः नापि सर्वसम्प्रतिपन्नः नैयायिकानामेव, अथापि अयं सर्वग्राही न स्यान्नाम अथापि व्यासतीर्थाः न्यायशास्त्रे स्वीयां विमर्शा दृष्टिं कथं व्यापृतवन्तः इत्यत्र इदम् एकम् अपूर्वं निदर्शनं भवितुमर्हति इत्युक्त्वा एतस्याः गोष्ठ्याः समायोजकान् संशोधनमन्दिरस्य निदेशकान् एवं प्राच्य दर्शनविभाग सम्बन्धिनः अधिकारिणश्च ICPR अधिकारिणश्च समभिनन्द्य सर्वेभ्यः श्रोतृभ्यः कृतज्ञतापूर्वकम् अभिनन्दनानि समर्पयामि। श्रीकृष्णार्पणमस्तु। आचार्येभ्यः नमस्कारान् समर्पयामि। आचार्यवर्याः तत्र इदानीमेव तत्र यूट्यूब् चानल् मध्ये नारायणवर्म इति विषयमधिकृत्यापि प्रवचनं कृतवन्तः। तथा अत्र तर्कताण्डव इति दुष्करं विषयमपि प्रवचनं कुर्वन्ति। तथा च प्रमेयप्रमाण उभयविषयेष्वपि निपुणाः एते आचार्यवर्याः इति वयं सर्वदापि स्मर्तुं शक्नुमः। तादृशेभ्यः आचार्यवर्येभ्यः नमस्कारान् समर्पयामि। इदानीम् आगतेभ्यः सर्वेभ्यः धन्यवादान् समर्पयितुम् अहं माधवाचार्यान् प्रार्थयामि। समर्पयन्तु इति माधवाचार्यान् प्रार्थयामि। श्रीगुरुभ्यो नमः। समभ्यस्त न्याय वेदान्तः संजीवाचार्य महोदयः स्वीय प्रौढशैल्या निर्दिष्ट समये कल्पकवादेन विचारसरणीं समवत् तस्मै धन्यवादाः। नैकशास्त्र विशारदः आचार्यः वेंकटेश महोदयः तर्कताण्डवोक्तरीत्या द्वैत सिद्धान्तम् अप्रकटयित् तस्मै धन्यवादाः। यथा युवसिंहनादः भवति तथा रुद्धसिंहनादः, परन्तु ज्ञानरुद्ध हरिनादः उत्तरोत्तरं वर्धयन्नेव अस्ति। न्यायशास्त्र अग्रण्यः, प्राप्त अनेक पुरस्काराः, अभिनव गदाधर भट्टाचार्याः अस्मद्गुरवः हरिदास भट्टाचार्याः अध्यक्षस्थानं समलङ्कृत्य गोष्ठ्याः मूल्यम् अवर्धयन् वयं धन्याः। दूरादेव प्रतोष प्रभृति पंडिताः भागीतवन्तः, तेषामपि धन्यवादाः। लोकेस्मिन् बहवः पंडिताः जिज्ञासवश्च तथापि किमपि न प्रसंगेस्मिन् श्रीनिधि प्याटी महोदयः दुर्लभ योजकपात्रं सम्यक् निर्वहन् गोष्ठीभूतः अस्ति। तस्मै अपि धन्यवादाः। पुनः आगामिनि मासेषु वयं सर्वे मेलिष्यामः। ओम स्वस्ति। इदानीं कार्यक्रमं कृष्णे समर्पयामि। श्रीकृष्णार्पणमस्तु।